మంత్రపుష్పం. ఓం వాం పుష్పం వేద పుష్పవాన్ ప్రజావాన్ పశుమాన్ భవతి చంద్రమా వా పాపాయం పుష్పం పుష్పవాన్ ప్రజావాన్ పశుమాన్ భవతి యా వేద ఏవం వేద యోం వామాయతనం వేద ఆయతనవాన్ భవతి అగ్నిర్వా ఆపాయతనం ఆయతనవాన్ భవతి యోగ్నోరాయతనం వేద ఆయతనవాన్ భవతి ఆపో వా అగ్నిరాయతనం ఆయతనవాన్ భవతి आयवं वेद योपामायतनं वेद आयतनवान् भवति वायुर्वा आपायतनम् आयतनवान् भवति यो वायुरेव आयतनं वेद आयतनवान् भवति आपो वायुरायतनम् आयतनवान् भवति आयवं वेद योपामायतनं वेद आयतनवान् भवति आसौ वै तपन्नपामायतनम् आयतनवान् भवति यो मुष्य तपतम आयतनम वेद आयतनवान् भवति आपो वा आमुष्य तपतम आयतनम आयतनवान् भवति आयवं वेद योपामायतनं वेद आयतनवान् भवति चंद्रमा आपायतनम आयतनवान् भवति यच्चंद्रमसि आयतनं वेद आयतनवान् भवति आपो वै चंद्रमन आयतनम आयतनवान् भवति आयवं वेद योपामायतनं वेद आयतनवान् भवति नक्षत्राणि पावा आपायतनम् आयतनवान् भवति यो नक्षत्राणाम् आयतनं वेद आयतनवान् भवति आपो वै नक्षत्राणाम् आयतनम् आयतनवान् भवति आयवं वेद योपामायतनं वेद आयतनवान् भवति पर्जन्यो वा पापायतनम् आयतनवान् भवति या पर्जन्यायतनम् आयतनं वेद आयतनवान् भवति आपो वै पर्जन्यस्यायतनम् आयतनवान् भवति आयवं वेद पोपामायतनं वेद आयतनवान् भवति संस्करणो वापायतनम् आयतनवान् भवति यत्संसरणायतनं वेद आयतनवान् भवति आपो संस्करणस्यायतनम् आयतनवान् भवति आयवं वेद योप्नस्नावं प्रतिष्ठं वेद विच्येव तिष्ठति ओम राजाधिराजाय प्रसह्य साहिने नमो वैवश्रवणाय कूर्महे नमो कामं कामाय मह्यमं कामेश्वरो वैश्रवणाय ददातु कुबेराय वैश्रवणाय महाराजाय ओम शांति शांति शांति।